तस्य अंधे सुचिराम सूक्ष्मं तस्मिन् सर्वं तस्य मध्ये महानर्वी विश्वाधिपिकरो उकिं शोभ्रं वने वन्यं क्षीणा आहारं नयति कितेन गुणानन चाय रश्मयन् स्यतन्दरा संता वयहि स्वं देहं तस्य मध्ये वनिशिका हरियोत्वाब

य कहाराय नमः ॐ ब्रह्म ॐ लायुः ॐ दलामः ॐ सत्यम् ॐ सर्वम् ॐ नमः अन्धश्च रतिमूरिषु आयामिश्रमूर्तिषु ृग्रं कृष्णस्व ब्रह्मत्वं प्रजापतिः ईशाद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोधिपति ब्रह्मदिव विष्णुप्रचोदयान्तोऽयम् यथा गच्छति सागरम् सर्वदेव केशवम् प्रति गच्छति श्रीकेषाम् प्रति गच्छति ऐ